हरि ओम जय जगदीश हरे स्वामी
सहितं नमामि सीतासमारूपितभागं मानो नमाम्यहं रघुवंशनाथं नमाम्यहं रघुवंशनाथं देवी प्रपन्नाति हरे प्रसीद प्रसीद मातु जगतो हितस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी चराचरस्य कृष्णाय वासुदेवाय हरे परमात्मने गोविन्दाय नमो नमः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखात् भवेत् मन्त्रहीनं क्रियाहीनं परिपूर्णं तदस्मै जलेन शीतलीकरणं पुष्पदेवताभिवन्दनम् आत्मा अभिवन्दनं महतीयो देवानां नवग्रहदेवताब्दिकल्पः